ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुदः निर्ययुर्भवनात् तस्मात् सप्ताचिवर्चसः महाबलपरिवारादनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठा परस्परजयैक्षिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिपतागिभिः दोयदस्वननिर्घोषैर्वाजिर्युक्तैर्महारथैः विस्फारयन्न संहृष्टास्तडिद्वन्द्वैवाम्बुदः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हदान् बभूवु शोकसम्भ्रान्ता सबान्धव सुहृज्जना ते परस्पर संघर्षात् तप्त काञ्चन भूषणः अभिभेदुर्हनुमन्तं तोरेण समवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिष्वणा वृष्टिमन्द इवाम्बोधा विचेर्नैरुताम्बुदः अवकीर्णस्तदस्ताभिर्हनुमान् शरवृष्टिभिः अभवत् संवृताकारः शैलाराटिव वृष्टिभिः ससरान् मोघयामास देशामाशु शरकभिः रथवेगं शवीराणां विचरन् विमलम्बरे सदैक्रीडिन् धनुष्मत् प्रिवो योमिन् वीरप्रकाशते धनुष्मत् प्रियता मेघैर्मारुत प्रभुपुरम्बरे सकृत्वा निनदं घोरं त्रासायं स्तां महाचमुम्।